शङ्कराय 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 मङ्गलं शाङ्करी समेतराय शङ्कराय मङ्गलं शङ्कराय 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 मङ्गलं शाङ्करी समेतराय शङ्कराय मङ्गलम् शङ्कराय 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 मङ्गलं शङ्करी समेतराय शङ्कराय मङ्गलम् आनन्दमङ्गलं परमानन्दमङ्गलम् आनन्दमङ्गलं परमानन्दमङ्गलं सदानन्दमङ्गलं शाश्वताय मङ्गलम् आनन्दमङ्गलं परमानन्दमङ्गलं सदानन्दमङ्गलं शाश्वताय मङ्गलं शङ्कराय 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 मङ्गलं शाङ्करी समेतराय शङ्कराय मङ्गलम् सीताराममङ्गलम् सीताराममङ्गलं राधेश्याममङ्गलं सीताराममङ्गलं राधेश्याममङ्गलं दत्तात्रेयमङ्गलम् आञ्जनेयमङ्गलं सीताराममङ्गलं राधेश्याममङ्गलं दत्तात्रेयमङ्गलम् आञ्जनेयमङ्गलं शङ्कराय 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 मङ्गलं शाङ्करी समेतराय शङ्कराय मङ्गलम्